ॐ श्रौत्रार्हन्ति चणैर्मुम्नेर्महर्षिभिरहृदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरः पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते भावकर्मतिङ् प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र चतुर्थः पाठः गतपाठः प्रवृत्तः। अस्मिन् चतुर्थे पाठे वयं सर्वादौ तत्र स्तु धातोः अवशिष्टानि रूपाणि लुङादिषु यानि आसन् तानि उक्तवन्तः। वस्तुतः लुड आरभ्यत्र रूपाणि अस्माभिः वक्तव्यान्यासन् तानि उक्तानि, यतः विगतपाठे अयं धातुः आरब्धः। तदनन्तरं तत्र ऋधातोः विषयगुणः स्मारितः, गुणोर्तिसंयोगाद्योः इति अतः अर्यते इत्यादीनि रूपाणि साधितानि, स्मृधातोः अपि स्मर्यते इत्यादीनि रूपाणि साधितानि। तत्र लुटि कश्चन विशेषः दृष्टः, यत् परत्वान्नित्यत्वाच्च गुणे रपरे कृते अजन्तत्वाभावे अपि उपदेशग्रहणात् चिण्वद्भावः इट् च भवत्येव इति तत्र अरिता अर्ता स्मारिता स्मर्ता इत्यादीनि रूपाणि भवन्ति इत्युक्तं। ततः गुणोर्ति इत्यत्र नित्यग्रहणानुवृत्तेः उक्तत्वात् न इह गुणः क्व संस्क्रियते इत्यादिषु गुणः न भवति इति पठितं। तदनन्तरम् अनिदितां हलुपधायाः क्ङिति इति न लोपे सति स्रस्यते, नाम स्रंसु इति धातौ नकारस्य लोपः भवति, स्रस्यते इत्यादीनि रूपाणि लभ्यन्ते इत्युक्तम्। इदितस्तु नन्द्यते इत्यादीनि च रूपाणि भवन्ति इति च उक्तं। सम्प्रसारणं तत्र यजधातोः विषये सम्प्रसारणमपि स्मारितम्, इज्यते इत्यादीनि रूपाणि भवन्ति इत्युक्तं। शीङ् धातोः अयङ्गिक्ङिति अयङ् इति आगमः विशेषेण स्मारितः, अतः शय्यते इत्यादीनि रूपाणि भवन्ति इत्युक्तं। नैव आगमः न, अयङ् इति आदेशः ङिदादेशः स्मारितः। तदनन्तरं तन्नु विस्तारे इति धातोः विषये तनोतेर्यकि इति सूत्रं पठितम्। आकारान्तः आदेशः वा स्यात् तनधातोः यकि परतः इति सूत्रस्य अर्थः दृष्टः। तायते तन्यते इत्यादीनि रूपाणि तत्र साधितानि। ततः ये विभाषा इति जन् धातोः आत्वविकल्पः अपि ग्रन्थकारेण तत्र स्मारितः। अतः जायते जन्यते इत्यादीनि रूपाणि तत्र दृष्टानि। ततः तप इति धातुमादाय विशेषः दृष्टः। तत्र आदौ तत्र लुङि विशेषः दृश्यमानः वर्तते, तपोनुतापे च इति दृष्ट एव यद्यपि विशेषः। तपश्च्लेश्चिण् न स्यात् कर्मकर्तरि अनुतापे च इति तत्र अर्थः उक्तः सूत्रस्य। अतः तत्र लुङि अन्वतप्त इति च रूपम् अपि साधितम्। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। तपश्च्लेरित्यादि तत्र कर्मकर्तरि प्रक्रियायाम् उदाहरिष्यति। अनुतापे कर्मलकारे उदाहरति। कर्मलकारे उदाहरति नाम कर्मणि प्रयोगाः भवन्ति। मया पूर्वं दोषवशात् अथवा प्रमादवशात् अकर्मकत्वम् उक्तं, तथा नास्ति। अत्र कर्मत्वम् अस्ति अस्य धातोः। तत्र तपसन्तापेति भुवादिगणे सकर्मकः भवति। तपदाहे इति चुरादिगणे अपि सकर्मकः भवति। तप ऐश्वर्यार्थे तु अकर्मकः भवति। सम्यक्, अस्तु। एवं तर्हि लडादिष्वपि अत्र रूपाणि सर्वेषु पुरुषेषु सर्वेषु च वचनेषु भवन्ति। पूर्वं मया प्रमादवशात् एकमेकमेव रूपम् उक्तं, तथा न बहुत्वमपि भवति। मध्यमपुरुषः उत्तमपुरुषः चापि तत्र भवति इति भावः। सम्यक्। ततः व्याख्यायां दृष्टं किं पठ्यमानमासीत् मया। अनुतापे कर्मलकारे उदाहरति अन्वतप्तपापेन इति, पापेन इति कर्तरि तृतीया इति मत्वा आह पापं कर्तृति
अनुपूर्वस्य तपेः पश्चात्तापार्थकत्वे असङ्गतिः न हि पापस्य सूर्यादिवत्तपनशक्तिरस्ति। शोकार्थकत्वे अकर्मकत्वापत्तिरित्यत आह अभ्याहत इति अनुपूर्वस्तपिरिह उपसर्गवशात् अभिहननार्थक इति भावः। तस्य च सकर्मकत्वात् कर्मलकार उपपद्यते इति मत्वा आह कर्मणि लुङीति। शोकार्थकत्वमाश्रित्य भावे वा लुङित्याह यद्वा पापेन पुंसा कर्त्रेति। तदेव नामस्य भावार्थ अकर्मकत्वमपि प्रतिपाद्यमानमस्ति, सकर्मकत्वं तु अस्त्येव इति भावः। सम्यक् इति एतावत् पर्यन्तः व्याख्याभागः अस्माभिः गते पाठे पठितः इत्यस्ति। अयं चतुर्थः पाठः अस्मत्क्रमे प्रवृत्तोऽभूत् भावकर्मतिङ्प्रकरणस्य। अधुना अस्मत्क्रमे भावकर्मतिङ्प्रकरणस्य अस्य पञ्चमः पाठः तत्र आरब्धो भवति। सम्यक् तत्र कर्मणि अपि भवति अत्र रूपाणि, भावे अपि भवन्ति इति कृत्वा एकवारं लट आरभ्य वयं सर्वाणि रूपाणि अत्र कथयामः कर्मलकारत्वेन। कर्मलकारत्वेन उक्तानि चेत् भावे तु स्वतः एव उक्तानि भवन्ति, अतः तत्र तु प्रथमपुरुषस्य एकवचनमेव वर्तते। सम्यक् लटि तप्यते तप्येते तप्यन्ते तप्यसे तप्येथे तप्यध्वे तप्ये तप्यावहे तप्यामहे। सम्यक् ततः लिटि तेपे तेपाते तेपिरे तेपिषे तेपाथे तेपिध्वे तेपे तेपि वहे तेपिमहे। लुटि तप्पा तप्तारौ तप्तारः तप्तासे तप्तासाथे तप्ताध्वे तप्ताहे तप्तास्वहे तप्तास्महे। लृटि तप्स्यते तप्स्येते तप्स्यन्ते तप्स्यसे तप्स्येथे तप्स्यध्वे तप्स्ये तप्स्यावहे तप्स्यामहे। लोटि तप्यतां तप्यतां तप्येतां तप्यन्तां तप्यस्व तप्येतां तप्यध्वं तप्यै तप्यावहै तप्यामहै। लङि अतप्यत अतप्येताम् अतप्यन्त अतप्यथाः अतप्येथाम् अतप्यध्वम् अतप्ये अतप्यावहि अतप्यामहि। विजङि तप्येत तप्येयातां तप्येरन् अतप्येथाः तप्येयाथां तप्येध्वं तप्येय तप्येवहि तप्येमहि। आशिलिङि तप्सीष्ट तप्सीयास्तां तप्सीरन् तप्सीष्ठाः तप्सीयास्थां तप्सीध्वं तप्सीय तप्सीवहि तप्सीमहि। लुङि अतप्ता अतप्ता लुङि अतप्ता इति तत्तु रूपम् अस्माभिः साध्यमानमेव अस्ति खलु। अतप्सा द्विवचने अतप्सथ अतप्साताम् अतप्ता अतप्साथाम् अतप्सता अतप्ताः अतप्साथाम् अतप्ध्वम् अतप्ते अतप्तावहि अतप्तामहि। सम्यक् लृङि नैव लुङि मध्यमपुरुषे उत्तमपुरुषे द्विवचने बहुवचने च अतप्स्वहि अतप्स्महि एवं रूपाणि स्युः वा सिचः श्रवणं स्याद् वा इति चिन्तनीयम् एकवारम्। अस्तु लृङि वदामः अतप्स्यत अतप्स्येताम् अतप्स्यन्त अतप्स्यथाः अतप्स्येथाम् अतप्स्यध्वम् अतप्स्ये अतप्स्यावहि अतप्स्यामहि इति इमानि रूपाणि। अस्तु इदानीं व्याख्याकारं पश्यामः। कर्मणि लुङ् इत्युक्तं खलु मूले किम् अन्वतप्तपापेन पापेन अयम् अन्वतप्ता इति किमपि तत्र अयं वा अथवा देवदत्तादिः कर्मत्वेन तत्र अध्याहार्यः तत्र पापं कर्तृभवति इत्युक्तमेव खलु। तेन अभ्याहतः इत्यर्थः। एवं खलु नाम पापेन सन्ताडितः इति वा भावः तत्र ग्राह्यः। ततः कर्मणि लुङ् इत्युक्तं भावेपि उपपादयति। तदेव व्याख्यात्र आरब्धमासीत् खलु शोकार्थकत्वमाश्रित्य नाम अस्य धातोः शोकार्थकत्वमाश्रित्य भावे वा लुङ् इत्याह नाम भावे अपि अत्र लुङ् गृहीतुं शक्यः अथवा लकाराः गृहीतुं शक्यन्ते। अतः यद्वा पापेन पुंसः कर्त्रा इति इत्युक्तमेव खलु। यद्वा मूले पश्यन्तु यद्वा पापेन पुंसः कर्त्रा अशोचि इत्यर्थः। पापेन पुंसा कर्त्रा अशोचि तत्र पापः इति
पापम् अस्य अस्ति इति अर्षाद्यच् पापः कश्चन पुमान् सः पापः तेन अशोचि इत्यपि अर्थः भवितुमर्हति। पश्यामः व्याख्याता किं कथयति। परिणामम् असमीक्ष्य सहसा किञ्चित् अकृत्यं कृत्वा पश्चात् दुःखम् अन्वभवत् इत्यर्थः। दुःखानुभवः शोकः धात्वर्थेनोपसङ्ग्रहादकर्मकः अकर्मकत्वमस्य धातोः भवति। शुच शोके अकर्मकः। पुत्रम् अनुशोचति इत्यत्र तु वियुक्तं पुत्रं स्मृत्वा शोचति इत्यर्थः। स्मरणे पुत्रस्य कर्मत्वात् द्वितीया इत्यविरोधः इति अस्य नाम अकर्मकत्वं पक्षे शोकार्थकं पुरस्कृत्य प्रतिपादितं वर्तते तावदेव। तथा चेत् प्रथमपुरुषस्य एकवचनमेव भवति इत्यपि न विस्मर्तव्यम्। सम्यक्। इदानीमग्रे कथयति व्याख्याता। अथ धाधातोश्च कर्मलकारे यकि विशेषमाः। एवं खलु। यतः धातुद्वयमपि सकर्मकत्वं वर्तते, सकर्मकत्वं भजते। सकर्मकः अस्ति दा धातुरपि अपि च धा धातुः अपि। सम्यक्। अतः किं तत्र कथयति दीयते इति। तत्र मूले उक्तं घुमास्था इति ईत्वम् इति ईत्वं घुमास्थागापाजाहाति संहति इति सूत्रं पूर्वं पठितमेव अस्ति अस्माभिः। अतः रूपाणि वदामः। दीयते दीयेते दीयन्ते दीयसे दीयेथे दीयध्वे दीये दीयावहे दीयामहे। सम्यक्। ततः लिटि वदामः। तत्र ददे ददाते ददिरे ददिशे ददाथे ददिध्वे ददे ददिवहे ददिमहे। लुटि अजन्तः धातुः अतः चिण्वदिट् भविष्यति। सम्यक्। व्याख्याता तु अग्रे किमपि न कथयति। मूले एकमेकमेव रूपं दत्तम् अस्ति। दीयते धीयते तावदेव। अस्तु। तर्हि प्रकृते लिटि कः विशेषः? अस्तु, लिटि उक्तानि खलु। लुटि इदानीं रूपाणि वक्तव्यानि सन्ति। तत्र अजन्तत्वात् चिण्वदिड् भावविकल्पः भविष्यति। एवं खलु। तत्र अग्रे चिण्वदिड् भावपक्षे युगागमः वक्ष्यते। तदर्थमग्रे सूत्रं पठनीयं वर्तते। तत् सूत्रं पठिष्यते युगागमविधायकं। परन्तु धातोः अपि अत्र लटि लिटि च रूपाणि वयं कथयामः। ततः परम् एव वयं लुटं प्रति गमिष्यामः। धीयते धीयेते धीयन्ते धीयसे धीयेथे धीयद्वे धीये धीयावहे धीयामहे। लिटि च दधे दधाते दधिरे दधिषे दधाते दधिध्वे दधे दधिवहे दधिमहे इति इमानि रूपाणि अत्र भवन्ति। ततः अग्रे लुटि रूपाणि वक्तव्यानि सन्ति। तदर्थं तु अग्रे युगागमः विशेषः वक्ष्यते। परन्तु अन्यमपि एकं धातुं स्वीकुर्वन्नस्ति ग्रन्थकारः अत्र। तमपि स्वीकुर्वन्तः एव वयम् अग्रे गच्छामः। कथयति व्याख्याता। ग्लै धातोः भावे अस्य भावे एव भवन्ति। यतो ग्लै हर्षक्षये इति खलु धातुः। लिटस्तादेशे अस्तु। तर्हि लटि कथं? लटि आदेश उपदेशे इत्यनेन ग्लायते इति रूपं भवति। कथयति लिटस्तादेशे एषादेशे आदेशः इति आत्वस्य अशिति इति निषेधमाशङ्क्याः आदेश इत्यत्र आदेशः इति अशितीति कर्मधारयादिसंज्ञकशकारादौ निषेधः। कोऽर्थः? कथयति
श चासौ इच्च इति कर्मधारयाश्रयणात् इतिसंज्ञकशकारादौ प्रत्यये परे आत्वस्य निषेधो लभ्यते। एषः शित्वेऽपि शकारेत्कत्वाभावात् निषेधाभावात् तस्मिन् एषि परे आत्वं भवत्येव इत्यर्थः। सम्यक्। जग्ले इति भवति, तदेव मूले उक्तं किम्, एषः आदिशित्वाभावात् तस्मिन् नात्वं जग्ले इति रूपं भवति इति भावः। समीचीनम्। आत्वे कृते आतो लोप इति च इति तस्य लोपः इति भावः इति ग्लैधातोः अपि लटः लिटः च रूपाणि उक्तानि। ग्लैधातोः तु एकमेकमेव रूपं भवति, अतः भावे अत्र रूपाणि सन्ति इति कृत्वा अधुना मनसि त्रयः अपि एते धातवः अस्माभिः स्थापनीयाः। के? धा, धा, ग्लै। ततः एव अग्रे तत्र अस्माभिः युकः विषयः पठनीयः अस्ति। यतः त्रयाणामपि धातूनाम् अस्माभिः लुट आरभ्य रूपाणि वक्तव्यानि सन्ति, इतोपि नोक्तानि सन्ति। समीचीनम्। आम्। सूत्रम् आतो युक्तण् कृतोः इत्यस्ति। तत्र आतः इति पञ्चम्यन्तं नैव षष्ठ्यन्तं रूपं भवति। षष्ठीविभक्तेः एकवचनान्तं भवति। युक् इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। चिण् कृतोः इति सप्तम्यन्तं, सप्तमीविभक्तेः द्विवचनान्तं भवति। चिण च कृत् च, चिणकृतौ तयोः, चिणकृतौ इतरेतरयोः द्वन्द्वः भवति अत्र। सप्तमी द्विवचनान्तमिदं रूपम्। व्याख्याता कथयति अङ्गस्य इत्यधिकृतम् आता विशेषितं तदन्तविधिः। अचोञ्यणिति इत्यतः ण्यणितीत्यनुवृत्तं कृत एव विशेषणं खलु, न तु चिणः तस्य णित्वाव्यभिचारात्। चिण् तु णिदेव अस्ति, अतः तदाह आदन्तानाम् इत्यादि मूले पश्यन्तु। आदन्तानां युगागमः स्यात्, नाम आदन्ताः सन्ति ये धातवः तेषाम्, अथवा आत्वादिना सम्पन्नाः सन्ति ये धातवः ग्लै इत्यादयः ग्ला इति रूपेण तेषां युगागमः स्यात् चिणि ङिति णिति कृति च। चिणपरतः यदि भवति, ङितपरतः यदि भवति, णितपरतः यदि भवति, कृत् प्रत्ययः च यदि कोऽपि परतः भवति तदा। सम्यक्। अतः पुनः दाधातुं प्रति आगच्छति व्याख्यातं। दायिता कथयति चिण्वदिटपक्षे युक्। सम्यक्। युगभावपक्षे दाता, अतः युगः पक्षे दायिता, दायितारौ, दायितारः, दायितासे, दायितासाथे, दायिताद्वे, दायिताहे, दायितास्वहे, दायितास्महे। युगभावपक्षे दाता, दातारौ, दातारः, दातासे, दातासाथे, दातासे, दातासाथे, दाताद्वे, दाताहे, दातास्वहे, दातास्महे। ततः अग्रे मूले तु तावत् आशीलिङ्गः रूपं दृश्यते, परन्तु अन्यानि अपि रूपाणि अस्माभिः अत्र साधनीयानि खलु। तत्र लृटि अपि एवमेव। तत्र चिण्वद्भावपक्षे इटः च पक्षे तत्र युकि सति दीयिष्यते, दीयिष्यते, दीयिष्यन्ते, दीयिष्यसे, दीयिष्येथे, दीयिष्यध्वे, दीयिष्ये, दीयिष्यावहे, दीयिष्यामहे। परन्तु गुमास्था कापाजहातिसाङ् हलि चिणोद्भावपक्षे तु ईत्वं न स्यात्, अतः दायिष्यते, दायिष्येते, दायिष्यन्ते, दायिष्यसे, दायिष्येथे, दायिष्यध्वे, दायिष्ये, दायिष्यावहे, दायिष्यामहे इति इमानि रूपाणि स्युः चिण्वद्भावपक्षे।
चिणोद्भावाभावपक्षे दास्यते दास्येते दास्यन्ते दास्यसे दास्येथे दास्यध्वे दास्ये दास्यावहे दास्यामहे। सम्यक्। ततः अग्रे आम् लोट्लकारः भवति। तत्र तु चिणोद्भावप्रसङ्गः नास्ति, सः तु आर्धधातुकलकारविषये एव। अतः अत्र तु ईत्वं केवलं भविष्यति। दीयतां दीयेतां दीयन्तां दीयस्व दीयेतां दीयध्वं दीयै दीयावहै दीयामहै। लङि अपि तथैव। अदीयत अदीयेताम् अदीयन्त अदीयथाः अदीयेथाम् अदीयध्वम् अदीये अदीयावहि अदीयामहि। विधिलिङि दीयेता दीयेयातां दीयेरन् दीयेथाः दीयेयाथां दीयेध्वं दीयेय दीयेवहि दीयेमहि। सम्यक्। आशीर्लिङ्गे रूपद्वयं दायिशीष्ट दासीष्ट नाम चिणोद्भावपक्षे दायिशीष्ट नाम युक् भविष्यति। दायिशीष्ट दायिषीयास्तां दायिषीरन् दायिशीष्ठाः दायिषीयास्तां दायिषीध्वं दायिषीय दायिषीवहि दायिषीमहि। युगभावपक्षे दासीष्ट दासीयास्तां दासीरन् दासीष्ठाः दासीयास्तां दासीध्वं दासीय दासीवहि दासीमहि। सम्यक्। लुङि अदायि द्विवचने अदायिषाताम् इति रूपं दत्तमस्ति। व्याख्याता स्थाग्भोरिच्चैत्येतद् बाधित्वा परत्वात् चिण्वदिटीकृते गुहास्थागापा इति इत्तुन्न अजादित्वात् पुनः स्थाग्भोरिच्च इति तु न भवति। अझलादित्वात् तत्र हि इको झलिति सूत्रात् झलित्यनुवृत्तं तथा च झलादिरेव सिच् किदिति लाभादिडादिः सिच् न कित् तत्संयोगादित्वमपि न भवति इत्याहुः। वस्तुतः सत्यपि तस्मिन्नात्र काचित् क्षतिः। सिचः कित्वेपि अनिगलक्षणया वृद्ध्या रूपसिद्धेरिति दिक्। सम्यक्। अस्तु तर्हि युगः पक्षे वदामः। अदायि अदायिषाताम् अदायिषत एवं खलु। अदायिष्ठाः अदायिषाताम् अदायिध्वम् अदायिषि अदायिष्वहि अदायिष्महि। तदभावपक्षे द्विवचनस्य रूपं दत्तमस्ति। अदिशातां कथं रूपाणि अदि अदिशाताम् अदिशत अदिष्ठाः अदिशाताम् अदिध्वम् अदिशि अदिष्वहि अदिष्महि इत्यादीनि रूपाणि भवन्ति। सम्यक्। एवं धा धातोः अपि रूपाणि सन्ति। अस्यापि एवमेव रूपाणि वक्तव्यानि। मूले तावत् लुङः एव रूपाणि दृश्यमानानि सन्ति, परन्तु वयं लुट आरभ्य सर्वाणि अपि रूपाणि वदिष्यामः। लुटि अत्रापि धायिता, यथा पूर्वं दायिता इति साधितं खलु। अत्र धायिता धायितारौ धायितारः धायितासि धायिता धायितासे धायितासाथे धायिताध्वे धायिताहे धायितास्वहे धायितास्महे। ततः धाता धातारौ धातार नाम युगभावपक्षे धाता धातारौ धातारः धातासे धातासाथे धातासाध्वे धातासे धातासाथे धाताध्वे धाताहे धातास्वहे धातास्महे। लृटि युकः पक्षे धायिष्यते धायिष्येते धायिष्यन्ते धायिष्यसे धायिष्येथे धायिष्यध्वे धायिष्ये धायिष्यावहे धायिष्यामहे। योगभावपक्षे धास्यते धास्येते धास्यन्ते धास्यसे धास्येथे धास्यध्वे धास्ये धास्यावहे धास्यामहे। लोटि धीयतां धीयेतां धीयन्तां धीयस्व धीयेथां धीयध्वं धीयै धीयावहै धीयामहै। लङि अधीयत अधीयेताम् अधीयन्त अधीयथाः अधीयेथाम् अधीयध्वम् अधीये अधीयावहि अधीयामहि। विधिलिङि धीयेत धीयेयातां धीयेरन् धीयेथाः धीयेयाथां धीयेध्वम् धीयेय धीयेवहि धीयेमहि। आशीर्लिङि युकः पक्षे धायिशीष्ट धायिषीयास्तां धायिषीरन् धायिशीष्ठाः धायिषीयास्तां धायिषीध्वम् धायिषीय धायिषीवहि धायिषीमहि। योगभावपक्षे धासीष्ट धासीयास्तां धासीरन् धासीष्ठाः धासीयास्तां धासीध्वं धासीय धासीवहि धासीमहि। लुङि
तत्र मूले द्विवचनस्य एकमेकं रूपं दत्तम् अस्ति। युगः पक्षे अधः येषातां, युगभावपक्षे अधिषातां रूपाणि वदामः। आदौ युगः पक्षे वदामः। अधः यि, अधः इषाताम्, अधः इषता, अधः इष्ठाः, अधः इषाथाम्, अधः युग्धम्, अधः यि, अधः इष्वहि, अधः इष्महि। युगभावपक्षे अधिषाताम्, अधिषता, अधिष्ठाः, अधिषाथाम्, अधिष्ठम्, अधिषे, अधिष्वहि, अधिष्महि इमानि रूपाणि भवन्ति। लृङि युगः पक्षे अधः इष्यता, अधः इष्येताम्, अधः इष्यन्त, अधः इष्यथाः, अधः इष्येथाम्, अधः इष्यध्वम्, अधः इष्यावहि, अधः इष्यामहि। तदभावपक्षे नाम युगभावपक्षे अधः स्यता, अधः स्येताम्, अधः स्यन्त, अधः स्यथाः, अधः स्येथाम्, अधः स्यध्वम्, अधः स्यावहि, अधः स्यामहि इति इमानि रूपाणि अत्र भवन्ति। सम्यक्। इदानीं लुङः अपि एकं रूपं दत्तमस्ति। अग्लायिषाताम्, अग्लासाताम्। अत्र तु क्रमलकार एव खलु इत्यपि स्मर्तव्यम्। अतः लटि तु अस्माभिः अस्य रूपं दृष्टमेव। ग्लायते, लिटि जग्ले इति खलु। लुटि ग्लायिता, ग्लाता रूपद्वयं। लृटि ग्लायिष्यते, ग्लास्यते। लोटि ग्लायतां, लङि ग्लायत, अग्लायत, विधिलिङि ग्लायेत, आशीलिङि ग्लायिषीष्ट इति युगः पक्षे, तदभावपक्षे ग्लासीष्ट। लुङि अग्लायिषाताम्, अग्लासाताम् इति द्विवचनरूपं कथं सम्भवति? ग्लैहर्षक्षये इत्यस्ति खलु। अतः हर्षक्षयः नाम अकर्मकत्वमेव खलु, अथवा सकर्मकत्वं प्रकारान्तरेण उच्यते वा इति द्रष्टव्यम्। सत्यम्, अकर्मकः एव अयं धातुः। अकर्मकश्चेत् तर्हि तु अस्य द्विवचने बहुवचने वा रूपं कथं? यतः व्याख्या मूले तु अग्लायिषाताम्, अग्लासाताम् इति द्विवचनस्य रूपं प्रदत्तं वर्तते। अतः ग्रन्थकारस्य यदि अकर्मकः एव अयं धातुः, तर्हि द्विवचनस्य रूपविकल्पप्रदर्शनम् अग्लायिषाताम्, अग्लासाताम् इति चिन्तनीयम्। अथवा धातोरस्य सकर्मकत्वं कया युक्त्या प्रतिपाद्यते तदपि द्रष्टव्यं। कदाचित् स्यात् युक्तिः, व्याख्यात्रा तु नोच्यमानं किमपि अस्मिन् विषये वर्तते। तत्त्वबोधिन्यामपि न दृश्यते, एवं खलु। अतः चिन्तनीयम् अत्र। यतः अयं भवादिप्रकरणे अकर्मकः धातुः पठितः अस्माभिः। अकर्मकः चेत् तर्हि अस्य सकर्मकत्वं कथं सम्पद्यते? नाम अन्यः एव कश्चन अर्थः, नाम धातोः धात्वर्थान्तरम् इति गृहीत्वा कदाचित् तस्य सकर्मकत्वं प्रतिपाद्येत यदि, तर्हि तु वक्तुमपि शक्येत, अन्यथा तु न सम्भवति खलु इति। एवं खलु। अस्तु, इति लुङि। अन्यथा अग्लायि इति स्यात् लुङि अत्र रूपं मानव, नाम भावप्रयोगः एकवचनमेव यदि अत्र स्वीक्रियेत तर्हि अग्लायि तावदेव। एवं खलु। लृङि तु तत्र अग्लायिष्यत इति जण्मतुभावपक्षे, तदभावपक्षे अग्लास्यत इति च रूपं भवति। सम्यक्। इति कश्चन विशेषः।
यदि व्याख्यातुः अपि अभिमतं स्वीकुर्याम तर्हि तु प्रकृते तत्र धातोः अर्थान्तरं पुरस्कृत्य तर्हि तु द्विवचनं बहुवचनं वापि भवेत्। अतः एव सः अग्लायिषाताम् अग्लासाताम् इत्यादीनि रूपाणि द्विवचनस्यापि रूपद्वयम् उक्तवान् अस्ति। द्विवचनं तु अस्य कर्मप्रयोगे सत्येव सम्भवेत् बहुवचनं वा, अन्यथा न। सम्यक् भवतु, वयमत्र एतावदेव विचार्य अग्रे गच्छामः। अग्रे कथयति व्याख्याता, अथ हन् धातोः कर्मलकारे आह हन्यते। हन् धातुः तु सकर्मकः, अतः कर्मलकारे सम्भवति रूपम्। एवं खलु? तर्हि हन्यते इति उक्तं खलु मूले। हन्यते अत्र कथं लटि हन्यते हन्यते हन्येते हन्यन्ते हन्यसे हन्येथे हन्यध्वे हन्ये हन्यावहे हन्यामहे इति रूपाणि भवन्ति। सम्यक्। अग्रे कथयति अचिण्णलोरिति। तत्र मूले अचिण्णलोः इति उक्तेः हनस्तोन हनस्तोन हनः तः न। तत्र कथयति व्याख्याता, लुटि चिण्वदिटि वृद्धौ हनस्तो चिण्णलोः इति हनोनकारस्य तकारो न भवति चिण्वत्वादित्यर्थः। एवं खलु? अचिण्णलोः तस्य दलप्रयोजनम् अत्र आगत्य उपस्थापितम्। एवं खलु? कुत्वमिति मूले उक्तं खलु, हो हन्तेः इति कुत्वम्, अपि तु कुत्वम् अत्र भवति इति भावः। कथयति, तस्य णिति विहितस्य अत्र चिण्वत्वात् प्राप्तिरिति भावः। सम्यक्। अतः चिणोद्भावपक्षे घानिता घानितारो घानितारः मूले दत्तमस्ति खलु रूपं। घानिता से घानिता साथे घानिताध्वे घानिता है घानिता स्वहे घानिता स्महे। भावपक्षे हन्ता हन्तारौ हन्तारः हन्ता से हन्ता साथे हन्ताध्वे हन्ता हे हन्ता स्वहे हन्ता स्महे। लृटि घानिष्यते इति दत्तं। व्याख्याता कृते ऋद्धनोः स्ये इति बाधित्वा नित्यत्वात् चिण्वदिट् ऋद्धनोः इति तु चिण्वदिटि कृते न भवति इत्यनित्यं तस्य वलीत्यनुवृत्तेरिति भावः। एवं खलु? अतः तत्र चिण्वद्भावपक्षे घानिष्यते घानिष्येते घानिष्यन्ते घानिष्यसे घानिष्येथे घानिष्यध्वे घानिष्ये घानिष्यावहे घानिष्यामहे। चिणोद्भावाभावपक्षे हनिष्यते इत्यपि मूले दत्तमस्ति रूपं खलु। रूपाणि वदामः। हनिष्यते हनिष्येते हनिष्यन्ते हनिष्यसे हनिष्येथे हनिष्यध्वे हनिष्ये हनिष्यावहे हनिष्यामहे। सम्यक्। ततः अग्रे आशीलिङ्गः चर्चाम् एषः कुर्वन् अस्ति, परन्तु वयं लोडादिषु अपि रूपाणि वदामः। लोटि हन्यतां हन्येतां हन्यन्तां हन्यस्व हन्येथां हन्यध्वं हन्यै हन्यावहै हन्यामहै। लङि अहन्यत अहन्येताम् अहन्यन्त अहन्यथाः अहन्येथाम् अहन्यध्वम् अहन्ये अहन्यावहि अहन्यामहि। विधिलिङि हन्येत हन्येयातां हन्येरन् हन्येथाः हन्येयाथां हन्येध्वं हन्येय हन्येवहि हन्येमहि। आशीर्लिङि व्याख्याता कृते, ननु आशीर्लिङि घानिशीष्ट इत्यत्र हन्सीष्ट इति स्थिते परमपि चिण्वत्वं बाधित्वा वधादेशः प्राप्नोति। आर्धधातुके विवक्षिते विहितत्वेन वधादेशस्य अन्तरङ्गत्वात् इत्यतः आह आशीर्लिङि वधादेशस्य अपवादश्चिणोद्भाव इति मूले उक्तं खलु।
आशीर्लिङ्गि वधादेशस्य अपवादः कः चिण्वद्भावः इति कथयति। ननु घानिता इत्यादौ अप्राप्तेऽपि वधादेशे आरम्भात् कथं वधादेशस्य चिण्वद्भावः अपवादः स्यादित्यतः आर्धधातुके सीयुडिति। मूले पश्यन्तु, आर्धधातुके सीयुटीति विशेषविहितत्वात् कथयति। सिसिच सीयुट् इति सूत्रे अजन्तस्य से, अजन्तस्य सिचि, अजन्तस्य आर्धधातुके सीयुटि, अजन्तस्य तासौ इत्यजन्तस्य चत्वारि वाक्यानि। एवं हन ग्रहदृशामप्यैकैकस्य चत्वारि वाक्यानि इति स्थितिः। तत्र हनः आर्धधातुके सीयुटि चिण्वदिट् विधिः निरवकाशत्वात् वधादेशापवादः अप्राप्ते एव वधादेशे आरम्भात्। वधादेशस्तु न चिण्वदिटोपवादः तस्य वध्यात् इत्यत्र कर्तरि-लुङि चरितार्थत्वादिति भावः। सम्यक्, अतः अपवाद एव अयम्। सम्यक्। अतः घानिशीष्ट घानिशीयास्तां घानिशीरन् घानिशीष्ठाः घानिशीयास्थां घानिशीढ्वं घानिशीया घानिशीवहि घानिशीमहि इति इमानि रूपाणि अत्र भवन्ति। पक्षे इति मूले उक्तं पक्षे वधिशीष्ट तत्र कथयति। चिण्वद्वाभावपक्षे हनो वधलिङ्गि इति वधादेशे वलादिलक्षणे इति अतो लोपे रूपं वधादेशस्य अदन्तत्वात्। अग्रे कश्चन विचारः व्याख्यातः उच्यमानः अस्ति, पठामः। न च हनधातोः अनुदात्तत्वादुपदेशे एकाच्त्वात् तदीयवधादेशस्यापि तथाविधत्वात् इह कथं वदादिलक्षणः इति वाच्यम्। एकाचुपदेशे इत्यत्र अचः इत्येकत्वसामर्थ्यात् एकत्वे सिद्धे पुनरेकग्रहणबलेन क्व अच एकाचुपदेशेन दातव्यं कथयति। यः उपदेशे एकाजेव न तु कदाप्यनेकाजिति लभ्यते तेन वधेर्हन्त्युपदेशमादाय एकाचोऽपि न निषेधः। अयं विचारः पूर्वमागतः अस्ति, पठितः अस्ति। एकाचोपदेशेन दातात् इत्यत्र एव पठितः वर्तते। कथयति आदेशोपदेशे अनेकात्वादित्युक्तं प्राक् तदेव स्मारयति, नाम एतत् पूर्वम् उक्तं वर्तते इति भावः। अतः पक्षे वधिशीष्ट वधिशीयास्तां वधिशीरं वधिशीष्ठाः वधिशीयास्थां वधिशीढ्वं वधिशीय वधिशीवहि वधिशीमहि इमानि रूपाणि भवन्ति। ततः भावकर्मणोः क्षन्तव्यः कर्मणि लुङि व्याख्यातः कथयति। लुङि तु सिचश्चिणि उपधः वृद्धौ कुत्वेन घः। एवं खलु। आत्मनेपदेष्वन्यतरस्याम् इति वधादेशाभावः। सम्यक्। अतः अघानि इति रूपं भवेत्। मानवः कुत्वादिकं कृत्वा अघानि अघानिषातां, मूले अघानिषाताम् इति रूपं दत्तमस्ति खलु। अघानि अघानिषाताम् अघनिषत अघानिष्ठाः अघानिषाताम् अघनिट्वम् अघानिषि अघानिष्वहि अघानिष्महि इति इमानि रूपाणि चिण्वद्भावपक्षे प्रदत्तानि सन्ति। एवं खलु। अघानिषाताम् अहसाताम् इति रूपम् अपि दत्तम् अस्ति खलु मूले। व्याख्यातः कथयति, पश्यामः। अघानिषाताम् इत्यत्र कथयति चिण्वदिटि वधादेशाभावपक्षे रूपम् अस्तु। अहसाताम् अहसातां कथयति चिण्वदिटभावपक्षे हनः सिचित्वात् अनुदात्तोपदेशवनतितनोत्यादि नाम अनुनासिकलोपः इति अनुनासिकलोपः। पक्षे अहसातां नाम चिण्वदिडभावपक्षे इदं रूपं भवति। सम्यक्। बहुवचने किम् अहसत एवमपि स्यात् खलु।
अघानिष्ठाः एवं खलु द्विवचने अघानिषाथाम् इत्युक्तमेव खलु तर्हि अन्यदपि रूपं स्यात् खलु किम् अहसाथाम् एवं खलु एवमेव बहुवचने अपि तर्हि अहसध्वम् इत्यपि स्यात् उत्तमपुरुषे अपि अघानिषि अहास्वहि अहास्महि अहस्वहि अहस्महि इति एवं रूपाणि स्युः खलु यतः चिण्वदिडभावपक्षे हनहसिच् इति कित्वं भवति अनुदात्तोपदेश इत्यादिना नकारलोपः भवति इति उच्यमानमस्ति खलु अतः द्विविधानि रूपाणि तु इमानि तृतीया अपि विधा अस्ति काचित् वधादेशपक्षः तदेव कथयति पक्षे वधादेशः अवधिषाताम् कथयति आत्मनेपदेष्वन्यतरस्यामिति वधादेशपक्षे इत्यर्थः तेन वधादेशविकल्पः खलु अतः कथं रूपाणि क्षन्तव्यः अवधिषाताम् अवधिषत अवधिष्ठाः अवधिषाथाम् अवधिढ्वम् अवधिषि अवधिष्वहि अवधिष्महि इति इमानि रूपाणि व्याख्याता कथयति अवधिषाताम् इत्यत्र कथयति किं कथयति आत्मनेपदेष्वन्यतरस्यामिति वधादेशस्यापि पाक्षिकतया अप्राप्तेऽपि वधादेशे चिण्वत्वस्य आरम्भात् नापवादत्वम् इति भावः एवं खलु ततः लृङः अपि एकमेकं रूपम् उक्तं वर्तते मूले अघानिष्यत अहनिष्यत चिण्वदिडपक्षे अघानिष्यत अघानिष्येताम् अघानिष्यन्त अघानिष्यथाः अघानिष्येथाम् अघानिष्यध्वम् अघानिष्ये अघानिष्यावहि अघानिष्यामहि चिण्वदिडभावपक्षे अहनिष्यत अहनिष्येताम् अहनिष्यन्त अहनिष्यथाः अहनिष्येथाम् अहनिष्यध्वम् अहनिष्ये अहनिष्यावहि अहनिष्यामहि इति इमानि अत्र रूपाणि भवन्ति ततः अग्रे कथयति ननु चिणि वधादेशस्य दृष्टत्वात् स्यादिषु चिण्वत्वात् वधादेशः स्यात् इत्याशङ्क्य परिहरति न चेत्यादिना मूले पश्यन्तु न च स्यादिषु चिण्वदिति अतिदेशात् वधादेशः स्यादिति वाच्यं कुतः अङ्गस्य मूले पश्यन्तु अङ्गस्य इति अधिकारात् आङ्गस्यैव अतिदेशात् तदेति वधादेशस्तु द्वैतीकः न त्वङ्गाधिकार इति भावः खलु अतः चिण्वदिट्पक्षे प्रकृते वधादेशः नैव शङ्क्यः इति भावः सम्यक् इति इदानीं चिण्वद्भावविधायके सूत्रे हन् इति धातोः अनन्तरं ग्रहधातुः अस्ति तदनन्तरं दृशधातुः वर्तते हन् इति धातोः विषये कः विशेषः उच्यमानः अस्ति इति एकवारं पश्यामः व्याख्याता कथयति अथ ग्रह उपादाने इत्यस्मात् अदुपदहात् नाम अकारोपदः अयं धातुः कर्मलकारे उदाहरति यतः सकर्मकः अयं धातुः अतः किं गृह्यते कथयति ग्रहिज्य इति सम्प्रसारणं तर्हि कथं रूपाणि गृह्यते गृह्येते गृह्यन्ते गृह्यसे गृह्येथे गृह्यध्वे गृह्ये गृह्यावहे गृह्यामहे इमानि रूपाणि अत्र भवन्ति अग्रे कथयति किं कथयति अथ लुटि एषः लुटि गच्छन्नस्ति परन्तु ततः पूर्वं लिट् अस्ति खलु लिटि अपि रूपाणि वदामः जगृहे जगृहाते जगृहिरे जगृहिषे जगृहाते जगृहिढ्वे जगृहे जगृहिवहे जगृहीमहे एवं खलु
कथयति अथ लुटि तासि चिण्वदिटि तत्र लेखनदोषः आसीत् केनचन परिष्कृतः अस्ति हस्तेन परिष्कृतस्य पुनः पुस्तकस्य टङ्कणं कृतमस्ति अस्तु तासि चिण्वदिटि ग्रहो लिटि दीर्घः इति दीर्घमाशङ्क्याः चिण्वदिटो न दीर्घत्वमिति मूले उक्तं खलु तत्र चिण्वदिटो न दीर्घत्वं व्याख्याता कथयति कुत इत्यतः प्रकृतस्येति कथयति प्रकृतस्य वलादिलक्षणस्य एव इटः ग्रहो लिटि दीर्घः इत्यनेन दीर्घविधानात् कथयति वलादिलक्षणस्य इटः प्रकृतत्वात् तस्य एव ग्रहो लिटि दीर्घः इति दीर्घविधौ ग्रहणं न तु चिण्वदिटः इति भाष्ये स्पष्टम् चिण्वदिटः इत्यनेन यः इडविधानं क्रियते तस्य अत्र दीर्घाय ग्रहणं न भवति इति भावः क्व ग्रहो लिटि दीर्घः इत्यत्र एवं खलु ग्राहिता कथित चिण्वदिटि रूपम् ग्राहिता ग्राहितारो अत्र ह्रस्वहीकारः एव भवति इति भावः ग्राहिता ग्राहितारो ग्राहितारः ग्राहिता से ग्राहिता साथे ग्राहिताद्धे ग्राहिता हे ग्राहिता स्वहे ग्राहिता स्महे चिण्वदिडभावपक्षे गृहीता इत्युक्तम् अस्ति खलु व्याख्याता कथयति गृहीतेति चिण्वदिडभावपक्षे वलादिलक्षणस्य इटो दीर्घे रूपं सम्यक् अतः गृहीता गृहीतारु गृहीतारः गृहीतासे गृहीतासाथे गृहीताद्वे गृहीता हे गृहीता स्वहे गृहीता स्महे गृहीता लृटि चिण्वदिडपक्षे ग्राहिष्यते ग्राहिष्येते ग्राहिष्यन्ते ग्राहिष्यसे ग्राहिष्येथे ग्राहिष्यद्वे ग्राहिष्ये ग्राहिष्यावहे ग्राहिष्यामहे चिण्वदिडभावपक्षे ग्रहीष्यते ग्रहीष्येते गृहीष्यन्ते गृहीष्यसे गृहीष्येथे गृहीष्यद्वे गृहीष्ये गृहीष्यावहे गृहीष्यामहे ततः लोटि गृह्यतां गृह्येतां गृह्यन्तां गृह्यस्व गृह्येथां गृह्यध्वं गृह्ये गृह्यै गृह्यावहै गृह्यामहै लङि अगृह्यता अगृह्येताम् अगृह्यन्त अगृह्यथाः अगृह्येथाम् अगृह्यध्वम् अगृह्ये अगृह्यावहि अगृह्यामहि विधिनि गृह्येता गृह्येयातां गृह्येरन् गृह्येथाः गृह्येयाथां गृह्येध्वं गृह्येया गृह्येवहि गृह्येमहि आशीर्लिङ्गि मूले कथयति चिण्वदिट्पक्षे ग्राहिशीष्ट रूपाणि सर्वाणि वदामः ग्राहिशीष्ट ग्राहिषीयास्तां ग्राहिषीरन्न ग्राहिशीष्ठाः ग्राहिषीयास्थां ग्राहिषीढ्वं ग्राहिषीय ग्राहिषीवहि ग्राहिषीमहि सम्यक् ततः अग्रे आम् चिण्वदिडभावपक्षे ग्रहीशीष्ट ग्रहीषीयास्तां ग्रहीषीरन् ग्रहीषीष्ठाः ग्रहीषीयास्थां ग्रहीषीढ्वं ग्रहीषीय ग्रहीषीवहि ग्रहीषीमहि लुङि मूले अग्राहि अग्राहिषाताम् अग्रहिषातां नाम अग्रहिषाताम् इति चिण्वदिडभावपक्षरूपं दत्तमस्ति अग्राहि अग्राहिषाताम् इति चिण्वदिडपक्षे रूपाणि वदामः आदौ चिण्वदिडपक्षे रूपाणि चिण्वदिट्पक्षे रूपाणि वदामः अग्राहि अग्राहिषाताम् अग्राहिषत अग्राहिष्ठाः अग्राहिषाथाम् अग्राहिढ्वम् अग्राहिषि अग्राहिष्वहि अग्राहिष्महि चिण्वदिडभावपक्षे अग्रहि अग्रहिषाताम् अग्रहिषत अग्रहिष्ठाः अग्रहिषाथाम् अग्रहिढ्वम् अग्रहिषि अग्रहिष्वहि अग्रहिष्महि लृङि चिण्वदिट्पक्षे अग्राहिष्यत अग्राहिष्येताम् अग्राहिष्यन्त अग्राहिष्यथाः अग्राहिष्येथाम् अग्राहिष्यध्वम् अग्राहिष्ये अग्राहिष्यावहि अग्राहिष्यामहि
चिण्वदिडभावपक्षे अग्रहीष्यत अग्रहीष्येताम् अग्रहीष्यन्त अग्रहीष्यथाः अग्रहीष्येथाम् अग्रहीष्यध्वम् अग्रहीष्ये अग्रहीष्यावहि अग्रहीष्यामहि इति इमानि रूपाणि भवन्ति। ततः अग्रे अथ दृशेः कर्मलकारे उदाहरति। इदानीं दृशधातुः अपि तत्र सिसिच इत्यादिसूत्रे गृहीतः खलु दृशधातुः तद्विषये कथ्यते। अथ दृशेः कर्मलकारे उदाहरति यतः सकर्मकः अयं धातुः एवं खलु दृश्यते एवं खलु दृश्यते दृश्येते दृश्यन्ते दृश्यसे दृश्येथे दृश्यध्वे दृश्ये दृश्यावहे दृश्यामहे एवं किल। व्याख्याता कथयति लिटि ददृशे रूपाणि वदामः। ददृशे ददृशाते ददृशिरे ददृशिषे ददृशाथे ददृशिध्वे ददृशे ददृशिवहे ददृशिमहे कथयति। लुटितासि चिण्वदिट् पक्षे दर्शिता एवं खलु। मूले तु न दत्तं, मूले तु साक्षात् अग्रे लुङः एव दत्तम् एवं खलु। अग्रे कथयति चिण्वत्वाभावे सृजिदृशोर्झल्यमिति अम् अतः द्रष्टा इति रूपं भवति। रूपाणि वदामः। आदौ चिण्वदिट् पक्षे दर्शिता दर्शितारौ दर्शितारः दर्शितासे दर्शितासाथे दर्शिताध्वे दर्शिताहे दर्शितास्वहे दर्शितास्महे। चिण्वदिडभावपक्षे द्रष्टा द्रष्टारौ द्रष्टारः द्रष्टासे द्रष्टासाथे द्रष्टाध्वे द्रष्टाहे द्रष्टास्वहे द्रष्टास्महे। लृटि व्याख्याता कथयति दर्शिष्यते द्रक्ष्यते नाम चिण्वदिट् पक्षे दर्शिष्यते इति रूपम्। दर्शिष्यते दर्शिष्येते दर्शिष्यन्ते दर्शिष्यसे दर्शिष्येथे दर्शिष्यध्वे दर्शिष्ये दर्शिष्यावहे दर्शिष्यामहे। तदभावपक्षे द्रक्ष्यते द्रक्ष्येते द्रक्ष्यन्ते द्रक्ष्यसे द्रक्ष्येथे द्रक्ष्यध्वे द्रक्ष्ये द्रक्ष्यावहे द्रक्ष्यामहे। आशीलिङ्गः रूपं दत्तमस्ति व्याख्यात्रा दर्शिशीष्ट। परन्तु ततः पूर्वं लृटः अनन्तरं लोटः अपि रूपं वक्तव्यं खलु तद्वदामः। दृश्यतां दृश्येतां दृश्यन्तां दृश्यस्व दृश्येथां दृश्यध्वं दृश्यै दृश्यावहै दृश्यामहै। लङि अदृश्यता अदृश्येताम् अदृश्यन्त अदृश्यथाः अदृश्येथाम् अदृश्यध्वम् अदृश्ये अदृश्यावहि अदृश्यामहि। विधिलिङि दृश्येता दृश्येयातां दृश्येरन् दृश्येथाः दृश्येयाथां दृश्येध्वम् दृश्येय दृश्येवहि दृश्येमहि। ततः आशीर्लिङि दर्शिशीष्ट दर्शिशीयास्तां दर्शिशीरन्न दर्शिशीष्ठाः दर्शिशीयास्थां दर्शिशीढ्वम् दर्शिशीय दर्शिशीवहि दर्शिषीमहि इति चिण्वदिट् पक्षे रूपं व्याख्याता उक्तं। तदभावपक्षे कथयति व्याख्याता चिण्वदिडभावे तु लिङ्सिचावात्मनेपदेषु इति कित्वात् सृजिदृशोर्झल्यमगिति अम् इत्यं नापि लघुपदगुणः दृक्षीष्टा सम्यक्। दृक्षीष्ट दृक्षीयास्तां दृक्षीरन्न दृक्षीष्ठाः दृक्षीयास्थां दृक्षीढ्वं दृक्षीय दृक्षीवहि दृक्षीमहि सम्यक्। अदर्शीति लुङि अस्ति अदर्शी अदर्शिषाताम् व्याख्याता कथयति चिणि लघुपदगुणः क्व अदर्शी एवं खलु। अदर्शिषातां तत्र कथयति व्याख्याता चिण्वद्दिटि रूपं कथयति चिण्वत्वाभावे त्वाः। अस्तु आदौ चिण्वत्पक्षे एव रूपाणि कथयामः। अदर्शी अदर्शिषाताम् अदर्शिषत अदर्शिष्ठाः अदर्शिषाथाम् अदर्शिढ्वम् अदर्शिषि अदर्शिष्वहि अदर्शिष्महि। अग्रे कथयति चिण्वत्वाभावे त्वाः सिचः कित्वा दम्नेति सिचः कित्वा दम्नेति अदृक्षाताम्
कथयति लिङ्सिचावातनपदेषु इति सिचः कित्वा सृजदशोर्झल्यमकिति इत्यं न भवति अकिति पर्युदासादित्यर्थः। अतः तथा चेत् कथं रूपाणि? अदृक्षाताम् अदृक्षत एवं खलु मध्यमपुरुषे अदृक्षात्थाम् अदृक्ष्ध्वम् अदृक्ष्ध्वम् अथवा अदृक्षध्वम् उत्तमपुरुषे अदृक्ष्वहि अदृक्ष्महि इमानि अपि रूपाणि ज्ञेयानि। लृङ्लकारे अपि रूपाणि तत्र चिण्वदिट्पक्षे अदर्शिष्यत अदर्शिष्येताम् अदर्शिष्यन्त अदर्शिष्यथाः अदर्शिष्येथाम् अदर्शिष्यध्वम् अदर्शिष्ये अदर्शिष्यावहि अदर्शिष्यामहि। चिण्वदिडभावपक्षे अद्रक्षत अद्रक्षेताम् अद्रक्ष्यन्त अद्रक्षथाः अद्रक्षेथाम् अद्रक्षध्वम् अद्रक्षे अद्रक्ष्यावहि अद्रक्ष्यामहि। इमानि अत्र रूपाणि भवन्ति। सम्यक्। अग्रे गृ धातोः विशेषं कथयति, व्याख्याता कथयति। अथ गृ धातोः कर्मलकारे यकि ऋत इत्वे हलिचति दीर्घे गीर्यते इति रूपाणि भवन्ति। तस्य लुङि एव अग्रे विशेषः उच्यमानः अस्ति। वयं तु सर्वाणि अपि रूपाणि अत्र वदिष्यामः। कर्मलकारे इत्युक्तं तस्य कोऽर्थः? अयं धातुः सकर्मकः। सम्यक्। अतः गीर्यते गीर्येते गीर्यन्ते गीर्यसे गीर्येथे गीर्यद्धे गीर्ये गीर्यावहे गीर्यामहे। सम्यक्। तत्र लिटि कथयति जगरे। कथं रूपाणि? जगरे जगराते जगरिरे जगरिषे जगराथे जगरिद्धे जगरे जगरिवहे जगरिमहे। व्याख्याता कथयति लुटितासि चिण्वत्वपक्षे गारिता गारिता गारितारौ गारितारः गारितासि गारितासे गारितासाथे गारिताद्धे गारिताहे गारितास्वहे गारितास्महे। कथयति चिण्वत्वाभावे बलादिलक्षणे इति गुणेरपरत्वे गरिता गरीता प्लूतो वा इति दीर्घः। सम्यक्। अतः इटः ह्रस्वत्वे एव गरिता गरितारौ गरितारः गरितासे गरितासाथे गरिताद्वे गरिताहे गरितास्वहे गरितास्महे। दीर्घपक्षे गरीता गरीतारौ गरीतारः गरीतासे गरीतासाथे गरीताद्वे गरिताहे गरितास्वहे गरितास्महे। सम्यक्। इति लुटिरूपाणि। लृटि कथयति गारिष्यते इति चिण्वदिट् पक्षे गारिष्यते गारिष्येते गारिष्यन्ते गारिष्यसे गारिष्येथे गारिष्यद्धे गारिष्ये गारिष्यावहे गारिष्यामहे। चिण्वदिडभावपक्षे तत्र वृतो वा इत्यनेन ह्रस्वः यस्मिन् पक्षे न भवति तस्मिन् पक्षे गरिष्यते गरिष्येते। व्याख्याता गरिष्यति इति उक्तमस्ति खलु। गरिष्यते गरिष्येते गरिष्यन्ते गरिष्यसे गरिष्येथे गरिष्यद्धे गरिष्ये गरिष्यावहे गरिष्यामहे। ततः वृतो वा इत्यनेन दीर्घपक्षे गरीष्यते गरीष्येते गरीष्यन्ते गरीष्यसे गरीष्येथे गरीष्यद्धे गरिष्ये गरिष्यावहे गरिष्यामहे। लोटि गीर्यतां गीर्येतां गीर्यन्तां गीर्यस्व गीर्येथां गीर्यध्वं गीर्यै गीर्यावहै गीर्यामहै। लङि अगीर्यता अगीर्येताम् अगीर्यन्ता अगीर्यथाः अगीर्येथाम् अगीर्यध्वम् अगीर्ये अगीर्यावहि अगीर्यामहि। विधिलिङि गीर्येता गीर्येयातां गीर्येत गीर्येयातां गीर्येरन् गीर्येथाः गीर्येयाथां गीर्येध्वं गीर्येय गीर्येवहि गीर्येमहि। गारिशीष्ट इति चिण्वदिट्पक्षे लुङि क्षन्तव्य आशीलिङि कथयति गारिशीष्ट गारिशीयास्तां गारिशीरन्न गारिशीष्ठाः गारिशीयास्थां गारिशीढ्वं गारिशीय गारिशीवहि गारिशीमहि। कथयति चिण्वत्वाभावपक्षे तु लिङ्सिचौरात्मनेपदेषु इति इड्विकल्पः। सम्यक्।
कथयति इडभावपक्षे उश्च इति कित्वम् इत्त्वं रपरत्वं हलि च इति दीर्घः षत्वम् अतः गीर्षीष्ट गीर्षीष्ट गीर्षीयास्ताङ्गीर्षीरम् गीर्षीष्ठाः गीर्षीयास्ताङ्गीर्षीढ्वं गीर्षीय गीर्षीवहि गीर्षीमहि कथयति इट्पक्षे तु गरिषीष्ट गरिषीष्ट गरिषीयास्ताङ्गरिषीरन्न गरिषीष्ठाः गरिषीयास्ताङ्गरिषीढ्वं गरिषीय गरिषीवहि गरिषीमहि इति आशीलिङ्गि रूपाणि भवन्ति। लुङि तु विशेषः उच्यमानः वर्तते, तं विशेषं वयम् अग्रिमपाठे पठिष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहृदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तिङन्ते भावकर्मतिङ् प्रकरणस्यास्य अस्माकं क्रमे एषः पञ्चमः पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।